चन्द्रप्रभं पङ्कजसन्निविष्टं पाशाङ्कुशाभीतिभरान्ददानं मुक्तागलापाञ्जितसर्वगात्रं ध्यायेन् प्रसन्नं वरुणं स्वरिष्ट्यै त्वं वै जलपतिर्भूत्वा सर्वसस्याभिवृद्धये निमिन्द्रितो महेशेन पूर्वं त्रैलोक्यरक्षणे अस्माभिः प्रार्थितो मन्त्रैः अनावृष्टप्रपीडितैः अत्यत्रैलोक्यरक्षार्थम् अवशीघ्रं प्रवर्षय पाशवज्रधरं देवं वरदास्वयपाणिगम् अभ्रारूढं च सर्वेषं वृष्टयर्थं प्रणमाम्यहं यस्य केशेषु जीमुताः नद्यः सर्वाङ्गसन्दिशोः उषो समुद्रा सत्वार तस्मै तोयात्मने नमः पुष्कलावर्तकैर्मेघैः प्लावयन्तं वसुन्तरां विद्युत्कर्पितसम्पादं तोयात्मानं नमाम्यहम् आयातु वरुणः शीघ्रं प्राणिनां प्राणरक्षकः अतुल्यबलवानत्र सर्वसस्याभिवृद्धये ऋष्यशृङ्गाय मुनेय विबन्धकसूदाय च नमः शान्ताधिपतये सत्तुष्टिहेतवे अंगारकाय विद्महे रक्तवर्णाय धीमहि तन्नो भौमः प्रचोदयात् जोम्बगाय विद्महे पाशहस्ताय धीमहि तन्नो वरुणः प्रचोदयात् ॐ नमो भगवते वं वरुणाय जलाधिपतये मकरवाहनाय मेघवर्णाय पाशहस्ताय सर्वान् मेघान् आकर्षय आकर्षय मुञ्ज मुञ्ज शीघ्रं महावर्षं श्रावय श्रावय ये हीन्द्र ये हि वरुण ये हि ऋष्यशृङ्ग ये ह्यगस्त्य ये हि पर्जन्य ये ह्यपांवदे प्रोवादं जनय जनय पश्चात् त्वं प्रमापय प्रमापय ये ते नवग्रहा सत्यसम्पूर्णा सृष्टिं देहि पर्जन्यो।